इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः सुरेश चन्द शर्मा। आदौ मुख्य वार्ताः। वाणिज्योद्योग मंत्री पीयूष गोयलः प्रोक्तवान् यत् गतदिने भारतस्य आहत्य निर्यातः 50.7 अरबुद अमेरिकीय डॉलर इति राशितोप्यधिकः समंकितः। कृषि कार्यसमूहस्य द्वितीयं कृषि प्रतिनिधि उपवेशनम् अद्य प्रभृति समारभ्य मासस्यास्य 31 दिनांकं यावत् चंडीगढ़ नगरे समायोजयिष्यते। पाकिस्ताने विधि मंत्री मुख्य न्यायाधीशस्य विवेकाधीन शक्तीनाम् अवच्छिन्न सम्बद्धम् विधेयकम् नेशनल असेम्ब्ली इति सभायां प्रस्तुतवान्। अपि च क्रीडा वार्तासु त्रिराष्ट्र मैत्री पादकन्दुक प्रतिस्पर्धायां गतदिने मणिपुरस्य इम्फालस्थे खुमान लंपक क्रीडांगणे भारतेन किर्गिज गणराज्यं 2-0 इत्यन्तरालेन पराजितम्। अथ वार्ताः विस्तरेण। वाणिज्योद्योग मंत्री पीयूष गोयलः प्रोक्तवान् यत् गतदिने भारतस्य आहत्य निर्यातः 50.7 अरबुद अमेरिकीय डॉलर इति राशितोप्यधिकः समंकितः। सः प्रोक्तवान् यत् स्वातन्त्र्यस्य 75 वर्षावधौ इयम् उपलब्धिः बृहत्तमा वर्तते। गतदिने नवदेहल्यां एसोचेम इति वार्षिक सत्रं सम्बोधयन् श्रीगोयलः उदीरितवान् यत् वस्तु सेवा क्षेत्रयोः उत्कृष्टा वृद्धिः सञ्जाता। तेनोक्तं यत् G20 आध्यक्ष्येन भारतदेशाय विश्वस्तरे महत्तरं स्थानं समासादयितुं कश्चन महान् अवसरो प्रदत्तः। अतः उद्योग व्यवसायिभिः समग्रेपि विश्वे भारतस्य व्यवसाय बलं प्रदर्शयितुम् अस्यावसरस्य लाभः स्वीकर्तव्यः। कृषि कार्यसमूहस्य द्वितीयं कृषि प्रतिनिधि उपवेशनम् अद्य प्रभृति समारभ्य मासस्यास्य 31 दिनांकं यावत् चण्डीगढ़ नगरे समायोजयिष्यते। 21 सदस्यदेशानां 10 आमन्त्रितराष्ट्राणां अथ 10 अन्ताराष्ट्रियसंघटनानां प्रतिनिधयः एतस्मिन् द्वितीये कृषि प्रतिनिधि उपवेशने भागं भजिष्यन्ति। उपवेशनस्य प्रथमे दिने AMIS इत्येतेन प्रभागेन द्रुत प्रतिक्रिया विभागस्य 12वां सत्रं समायोजयिष्यते। एतेन प्रभागेन खाद्य आपणस्थितिः क्षमता निर्माण विज्ञानम् अथ आयात सम्बद्ध देशेषु वित्तीय कारकाणां प्रभावाः प्रकाशयिष्यन्ते। पाकिस्ताने विधि मंत्री मुख्य न्यायाधीशस्य विवेकाधीन शक्तीनाम् अवच्छिन्न सम्बद्धम् विधेयकम् नेशनल असेम्ब्ली इति सभायां प्रस्तुतवान्। वार्ताहर सूचनानुसारेण एतस्य विधेयकस्य उद्देश्यं मुख्य न्यायाधीशेन स्वतः संज्ञान सम्बद्ध विवेकाधीन शक्तीनाम् परिसीमं वर्तते। सदनेन प्रस्तावितं विधेयकं विचार विमर्शाय अनुमोदनाय च विधि न्याय सम्बद्ध स्थायी समितिं प्रति प्रेषितम्। पाकिस्तानस्य विधि मंत्री आजम नजीर तरार इत्यसौ गतदिने नेशनल असेम्ब्ली इति राष्ट्रिय संसद सभायां एतं विधेयकं प्रस्तुतवान्। कृष्णांगारक मन्त्रालयेन अद्य नवदिल्ल्यां कृष्णांगारकस्य 60% प्रभागानां 7वें प्रकल्पस्य सघोष विक्रय प्रक्रिया प्रारभ्यते। कृष्णांगारक मन्त्रालयेन 3 वर्षादपि अल्पसमये एव 87 यावत् भाण्डाराणां साफल्येन सघोष विक्रयः कृतः। एतस्मिन् प्रायेण 200 कोट्यधिक 33,000 यावत् रूप्यकाणां राजस्वं तथैव 3 लक्ष परिमितैः जनैः उद्योगाः प्राप्ताः भवितुं शक्नुवन्ति। अन्ते च क्रीडा वार्तासु त्रिराष्ट्र मैत्री पादकन्दुक प्रतिस्पर्धायां गतदिने मणिपुरस्य इम्फालस्थे खुमान लंपक क्रीडांगणे भारतेन किर्गिज गणराज्यं 2-0 इत्यन्तरालेन पराजितम्। प्रतिस्पर्धायां तृतीयं राष्ट्रदलं म्यांमार दलं पूर्वमेव भारतेन पराजितम् आसीत्। एतेन विजयेन सह भारतेन द्वयोः स्पर्धयोः उभे स्पर्धे विजिते। इति वार्ताः।